नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यभागवे ते नामहेशितान् च पतये नमो नमो विच्चैन् द्योहरिते ते पशूनां पतये नमो नमो सस्पिञ्चरा यकृषिमते पतीनां पतये नमो नमो पब्लुताय विघ्नागिने नानान् पतये नमो नमो हरिकेतायोपवीतिने कुस्तानां पतये नमो नमो भवष्यहे चैतगतां पतये नमो नमो रुद्राय तथाभिने क्षेत्राणां पतये नमो नमो सूताय सन्ध्याभवनानां पतये नमो नमो रोहितायस्तपतये विच्चाणां पतये नमो नमो मन्त्रिणीवाय छाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृता औषधीनां पतये नमो नमो उच्चैग्रोषाय ग्रन्थगते कुस्तीनां पतये नमो नमो कृष्णवीताय तय सत्त्वनां पतये नमः। नमः सहमानाय विद्याय व्याधिनीनां पतये नमो नमो ककुबाय निषङ्गिने स्वेनानां पतये नमो नमो निषङ्गिणे इषिधिपते तस्कराणां पतये नमो नमो परिपञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमो नमो सुखाविद्यो मुष्वतां पतये नमो नमो सिकाविद्यो ग्रन्थनाय ग्रन्थानां पतये नमो नमो।